हरि ओम श्री परमात्मने नमः। प्रभु नंद कुमारो में स्वामिनी वृषभानुजा। कृतार्थोऽहं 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 न संशय। ओम नमो भगवते वासुदेवाय। प्रथम स्कंदः नवमोऽध्यायः। सूत उवाच इति भीतः प्रजाद्रोहात् सर्वधर्मविवित्सया ततो विनशनं प्रागात् अत्र देवव्रतोपतत्। तदा ते भ्रातरः सर्वे सदस्वै स्वर्णभूषितैः अन्वगच्छन् रथैर्विप्रा व्यासधौम्यादयस्तथा। भगवानपि विप्रर्षे रथेन स धनञ्जयः स तैर्व्यरोचत नृपः कुबेर इव गुह्यकैः। दृष्ट्वा निपतितं भूमौ दिवश्च्युतमिवामरं प्रणेमुः पाण्डवा भीष्मं सानुगासः चक्रिणा। तत्र ब्रह्मर्षयः सर्वे देवर्षयश्च सत्तम राजर्षयश्च तत्रासन् द्रष्टुं भरतपुङ्गवम्। पर्वतो नारदो धौम्यो भगवान् बादरायणः बृहदस्सो भरद्वाजः सशिष्यो रेणुकासुतः। वसिष्ठ इन्द्रप्रमदस्त्रितोग्रत्समदोषितः कच्छीवान् गौतमोऽत्रिश्च कौशिकोऽथ सुदर्शनः। अन्ये च मुनयो ब्रह्मन् ब्रह्मरातादयो मलाः शिष्यैरुपेता आजग्मुः कश्यपाङ्गिरसादयः। तान् समेतान् महाभागान् उपलभ्य वसुत्तमः पूजयामास धर्मज्ञो देशकालविभागवेत्। कृष्णं च तत्प्रभावज्ञ आसीनं जगदीश्वरं हृदिस्थं पूजयामास माययोपात्तविग्रहम्। पाण्डुपुत्रानुपासीनान् प्रश्रय प्रेमसङ्गतान् अभ्याचष्टानुरागास्त्रैरन्धीभूतेन चक्षुषा। अहो कष्टम् अहो न्यायम् यदि यूयं धर्मनन्दनः जीवितुं नार्हत क्लिष्टं विप्रधर्माच्युताश्रयः। संस्थिते तिरथे पाण्डौ पृथा बाल प्रजावधूः युष्मत्कृते बहून् क्लेशान् प्राप्ता तोकवती मुहुः। सर्वं कालकृतं मन्ये भवतां च यदप्रियं शपालो यद्वशे लोको वायोरिव घनावलिः। यत्र धर्मसुतो राजा गदापाणिर्वृकोदरः कृष्णो स्त्रीगाण्डिवं चापं सुहत्कृष्णस्ततो विपत्। न यस्य कर्हिचिद्राजन् पुमान् वेद विधित्सितं यद्विजिज्ञासया युक्ता मुह्यन्ति कवयोऽपि। तस्मादिदं दैवतन्त्रं व्यवस्य भरतर्षभ तस्यानुविहितो नाथा नाथ पाहि प्रजाप्रभो। एष वै भगवान् साक्षात् आद्यो नारायणः पुमान् मोहयन् मायया लोकं गूढश्चरति वृष्णिषु।
अस्यानुभावं भगवान् वेदगुह्यतमं शिवः देवर्षिर्नारदः साक्षात् भगवान् कपिलो नृप। यं मन्यसे मातुलेयं प्रियं मित्रं शुहत्तमम् अकरो सचिवं दूतं सुहृदादथ सारथिम्। सर्वात्मनः समदृशो यद्वयस्यानहं कृतेः तत्कृतं मतिवैषम्यं निरवध्यस्य न क्वचित्। तथाप्येकान्तभक्तेषु पश्य भूपानुकम्पितं यन्मे संस्त्यजतः साक्षात् कृष्णो दर्शनमागतः। भक्त्यावेश्य मनो यस्मिन् वाचायन्नाम कीर्तयन् त्यजन् कलेवरं योगी मुच्यते कामकर्मभिः। सदेव देवो भगवान् प्रतीक्षतां कलेवरं यावदिदं हिनोम्यहम्। प्रसन्नः सारुणलोचनोल्लसन् मुखाम्बुजो ध्यान पथश्चतुर्भुजः। सूत उवाच युधिष्ठिरस्तदाकर्ण्य शयानं सरपञ्जरे अपृच्छद्विविधान् धर्मान् ऋषीणां चानुशृण्वताम्। पुरुषस्वभावविहितान् यथा वर्णं यथाश्रमं वैराग्यरागोपादिभ्याम् आम्नातो भयलक्षणान्। दानधर्मान् राजधर्मान् मोक्षधर्मान् विभागसः स्त्रीधर्मान् भगवद्धर्मान् समासव्यासयोगतः। धर्मार्थकाममोक्षाश्च सहोपायान् यथा मुने नानाख्यानेतिहासेषु वर्णयामास तत्त्ववेत्। धर्मं प्रवदतस्तस्य सकालः प्रत्युपस्थितः यो योगिनश्छन्दमृत्युर्वाञ्छतस्तुत्तरायणः। तदोपसंहृत्य गिरः सहस्रणीर्विमुक्तसङ्गं मन आदिपुरुषे कृष्णे लसत्पीतपटे चतुर्भुजे पुरः स्थिते मीलितद्रव्यधारयत्। विशुद्धया धारणया हताशुभस्तदीच्छयैवाशु गतायुधव्यथः। निवृत्त सर्वेन्द्रियवृत्तिविभ्रमस्तुष्टावजन्यं विसृजन् जनार्दनः। श्रीभीष्म उवाच इति मतिरुपकल्पिता वितृष्णा भगवति सात्वतपुङ्गवे विभूम्नि स्वसुखमुपगते क्वचिद्विहर्तुं प्रकृतिमुपेयुषि यद्भवप्रवाह। त्रिभुवनकमनं तमालवर्णं रविकरगौरवराम्बरं दधाने वपुरलककुलावृताननाब्जं विजयसखेरतिरस्तु मे नवध्या। युधितुरगरजो विधूम्रविश्वक् कचलुलितश्रमवार्यलङ्कृताशे मम निशितशरैर्विविध्यमान त्वचि विलसत्कवचेस्तु कृष्ण आत्मा। सपदि सखिवचो निशम्य मध्ये निजपरयोर्बलयोरथं निवेश्य स्थितवति परिसैनिकायुरक्षणा हृतवति पार्थ सखेरतिर्ममास्तु। व्यवहितप्रतनामुखं निरीक्ष्य
स्वजनवधाद्विमुखस्य दोषबुद्ध्या कुमतिमहरदात्मविद्ययाय चरणरतिः परमस्य तस्य मेस्तु स्वनिगमपहाय यत्मत्प्रतिज्ञां हृतमधिकर्तुमवप्लुतो रथस्थः धृतरथचरणोऽव्ययाचलद्गुरु हरेरिव हन्तुमिभं गतोत्तरीयः सितविशिखहतो विशीर्णदंशः क्षतजपरिप्लुत आततायिनो मे प्रसवमभिशसारमद्वदार्थं स भवतु मे भगवान् गतिर्मुकुन्दः विजयरथकुटुम्ब आत्ततोत्रे धृतहयरश्मिन् तच्छ्रिये क्षणीये भगवतिरतिरस्तु मे मुमूर्षोर्यमिह निरीक्ष्य हता गता स्वरूपम् ललितगतिविलासवल्गुहास प्रणय निरीक्षण कल्पितोरुमानः कृतमनुकृतवत्य उन्मदान्धः प्रकृतिमगन् किल यस्य गोपवध्वा मुनिगणनृपवर्यसङ्कुलेऽन्तः सदसि युधिष्ठिरराजसूय एषाम् अर्हणमुपपेद ईक्षणीयो मम दृश्यगोचर एष आविरात्मा तमिममहमजं शरीरभाजां हृदिधिष्ठितमात्मकल्पितानां प्रतिदृश्यमिव नैकधार्कमेकं समधिगतोऽस्मि विधूतभेदमोह सूत उवाच कृष्ण एवं भगवती मनोवाग्दृष्टिवृत्तिभिः आत्मन्यात्मानमावेश्य सोऽन्तः श्वास उपारमत् सम्पद्यमानमाज्ञाय भीष्मं ब्रह्मणि निष्कले सर्वे बभूवुस्ते तूष्णीं वयांसीव दिनात्यये तत्र दुन्दुभयो नेदुर्देवमानववादितः सशंसु साधवो राज्ञां खात्पेतुः पुष्पवृष्टयः तस्य निर्हरणादीनि सम्परे तस्य भार्गव युधिष्ठिरः कारयित्वा मुहूर्तं दुःखितोऽभवत् तुष्टुवुर्मुनयो हृष्टाः कृष्णं तद्गुह्यनामभिः ततस्ते कृष्णहृदयाः स्वाश्रमान् प्रययुः पुनः ततो युधिष्ठिरो गत्वा सह कृष्णो गजाव्ययं पितरं सान्त्वयामास गान्धारीं च तपस्विनीं पित्रा चानुमतो राजा वासुदेवानुमोदितः चकार राज्यं धर्मेण पितृपैतामहं विभुः। इति जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे युधिष्ठिरराज्यप्रलम्भो नाम नवमोत्सवः। श्रीबालकृष्णचरणार्पणमस्तु। ओं नमो भगवते वासुदेवाय। हरि ओं तत्सत्।